श्रीमद्भगवद्गीता पम् अध्यायम् श्रद्धात्रयविभागयोगम् अर्जुन उवाच ये शास्त्रविधिमुत्सृज्या यजन्ते श्रद्धया निता तेषा कृष्णा सत्वमाहोरजस्तमा श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेदिताम् शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारदा श्रद्धामयोऽयम् पुरुषो यो यचन्दे सातिगादेवान यच्छन्दे प्रेदान यक्षरक्षांसिराजसा प्रेदान् भूदगणांश्चान्ये यच्छन्दे तामसा जना आशास्त्रविहितं घोरं तप्यन्देतपोजना दम्भाहङ्गारसंयुक्ता कामरागबलाम्निता कर्षयन्तशरीरस्थं भूतग्राममचेतसा मां चैवान्तशरीरस्थम् तान् विद्या सुरनिश्चया आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपस्तधादानम् तेषाम् भेदमिमम् शृणु आयुषस्त्वबलारोह्य सुखप्रीति रस्यास्निग्धास्तिराहृद्या आहारा सात्विकप्रिया कड्वुम्लवणातुष्ण तीक्ष्ण रूक्षविदाहिना आहार राजसश्चेष्ठा पूरिपर्युषितम् च यत् उच्छिष्टमपि चामेध्यम् भोजनम् तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य यष्टव्यमेवेदि मना समाधाय स भिसन्तायतु फलम् दम्भार्थमपि चैवयद् इजते भरत श्रेष्ठ तम् यत्नम् विद्धिराजसम् विधिहीनवसृष्ठान्नम् मन्त्रहीनमदक्षिणम् श्रद्धाविरहितम् यज्ञम् तामसं परिचक्षते देवधिज गुरुप्राज्ञ पूजनम् शौचवार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते वाक्यं सत्यं सत्यम् प्रियहितम् च स्वाध्यायाभ्यसनं चैव वाङ्मयं तव उच्यते मनः प्रसाद सौम्यत्वम् तपो मानसमुच्यते श्रद्धया परया तप्तम् तबस्तत्रिविधं त्रिविधम् नरे अफलां काङ्क्षिभिरुक्ते सात्विकम् परिचक्षते सत्कारमानपूजार्थम् तबोदम्भेन चैवयद् क्रियते तदिह प्रोक्तम् राजसञ्चलमध्रुवम् मूढग्रहेणात्मनो यत्पीडया क्रियते तप परस्योत्साधनार्थम् वा तत्तामसमुदाहृतम् दातव्यमिदि यद्धानम् दीयतेनुपकारिणे देशे काले च पात्रे च तद्धानम् सात्विकम् स्मृतम् यत्तु प्रत्युपकारार्थम् फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्धानम् राजसं आदेशकाले यद्दानम् पात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् तत्तामसमुदाहृतम् ॐ तत्सदि निर्देशो स्मृता ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाकृत्य यज्ञदानतपक्रिया प्रवर्तन् देविधानोक्ता सततम् ब्रह्मवादिना तदित्यनभिसन्थाय फलम् यज्ञतपक्रिया दानक्रियाश्च विविधा क्रियन्दे मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपार्थयुज्यते यज्ञे दाने च स्थिति सदिति चोप्यते कर्म चैव तदर्थीयम् सदित्येवाभिधीयते अश्रद्धयाहुदम् दत्तम् तपस्तप्तम् कृतम् च यद् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह इति श्रीमद्भगवद्गीतासु बनिषल्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्ण अर्जुन श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ॐ नमो भगवते वासुदेवाय